नमो नमः। सप्तमी कक्षायाः रुचिरा इति पाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अधुना द्वितीयं पाठं पठामः। पाठस्य नाम अस्ति दुर्बुद्धिः विनश्यति। अस्मिन् भागे पाठस्य वाचनं विवरणं च कुर्मः। अधुना पाठस्य वाचनं कुर्मः। अस्ति मगधदेशे फुल्लोत्पलनामसरः। तत्र संकटविकटौ हंसौ निवसतः। कम्बुग्रीवनामकः तयोः मित्रम् एकः कूर्मः अपि तत्रैव प्रतिवसति स्म। अथ एकदा धीवराः तत्र आगच्छन् ते अकथयन्, वयं श्वः मत्स्यकूर्मादीन् मारयिष्यामः। एतत् श्रुत्वा कूर्मः अवदत्, मित्रे, किं युवाभ्यां धीवराणां वार्ता श्रुता? अधुना अहं किं करोमि? हंसो अवदताम्, प्रातः यद् उचितं तत् कर्तव्यम्। कूर्मः अवदत्, मैवं, तद् यथाहम् अन्यं ह्रदं गच्छामि तथा कुरुतम्। हंसो अवदताम्, आवां किं करवावा? कूर्मः अवदत्, अहं युवाभ्यां सह आकाशमार्गेण अन्यत्र गन्तुम् इच्छामि। हंसो अवदताम्, अत्र कः उपायः? कच्छपः वदति, युवां काष्ठदण्डम् एकं चञ्च्वा धारयताम्। अहं काष्ठदण्डमध्ये अवलम्ब्य युवयोः पक्षबलेन सुखेन गमिष्यामि। हंसो अकथयताम्, सम्भवति एषः उपायः, किन्तु अत्र एकः अपायोऽपि वर्तते। आवाभ्यां नीयमानं त्वाम् अवलोक्य जनाः किञ्चित् वदिष्यन्ति एव। यदि त्वम् उत्तरं दास्यसि तदा तव मरणं निश्चितम्। अतः त्वम् अत्रैव वस। तत् श्रुत्वा क्रुद्धः कूर्मः अवदत्, किमहं मूर्खः? उत्तरं न दास्यामि, किञ्चिदपि न वदिष्यामि। अतः अहं यथा वदामि तथा युवां कुरुतम्। एवं काष्ठदण्डे लम्बमानं कूर्मं गोपालकाः अपश्यन् पश्चात् अधावन् अवदन् च, हं हो, महदाश्चर्यं, हंसाभ्यां सह कूर्मोऽपि उड्डीयते। कश्चिद् वदति, यद्ययं कूर्मः कथमपि निपतति तदा अत्रैव पक्त्वा खादिष्यामि। अपरः अवदत्, सरस्तीरे दग्ध्वा खादिष्यामि। अन्यः अकथयत्, गृहं नीत्वा भक्षयिष्यामि इति। तेषां तद्वचनं श्रुत्वा कूर्मः क्रुद्धः जातः। मित्राभ्यां दत्तं वचनं विस्मृत्य सः अवदत्, यूयं भस्म खादत। तत्क्षणमेव कूर्मः दण्डात् भूमौ पतितः। गोपालकैः सः मारितः। अत एवोक्तं, सुहृदां हितकामानां वाक्यं यो नाभिनन्दति स कूर्म इव दुर्बुद्धिः काष्ठाद् भ्रष्टो विनश्यति। अधुना पाठस्य विवरणं पश्यामः। प्रथमं वाक्यं पठामः। अस्ति मगधदेशे फुल्लोत्पलनामसरः। अर्थात् मगधदेशे फुल्लोत्पलनामसरः अस्ति। सरः इत्युक्ते सरोवरः। सरोवरस्य नाम किं? फुल्लोत्पलम्। जानाति वा किमर्थं तस्य नाम फुल्लोत्पलम् अस्ति? फुल्लम् इत्युक्ते विकसितम्, उत्पलम् इत्युक्ते कमलम्। सः सरोवरः अनेकैः विकसितकमलैः युक्तः अस्ति। अतः तस्य सरोवरस्य नाम फुल्लोत्पलम् अस्ति। फुल्लोत्पलनामसरः कुत्र अस्ति? फुल्लोत्पलनामसरः मगधदेशे अस्ति। तत्र संकटविकटौ हंसौ निवसतः। तस्मिन् सरोवरे हंसद्वयम् अस्ति। संकटः विकटः इति तयोः नाम। निवसतः इत्युक्ते निवासं कुरुतः। निवसति इति एकवचनम् अस्ति, निवसतः इति द्विवचनम् अस्ति। तत्र कौ निवसतः? हंसौ निवसतः। हंसौ इति कर्तृपदम् अस्ति, द्विवचने अस्ति। अतः निवसतः इति क्रियापदम् अपि द्विवचने अस्ति। हंसयोः नाम किं जानाति वा? एकस्य नाम अस्ति संकटः, अपरस्य नाम अस्ति विकटः इति। संकटविकटौ हंसौ कुत्र निवसतः? संकटविकटौ हंसौ
तत्र निवसतः। तत्र इत्युक्ते तस्मिन् सरोवरे। कम्बुग्रीव नामकः तयोः मित्रम् एकः कूर्मः अपि तत्रैव प्रतिवसति स्म। तत्र एकः कूर्मः आसीत्, तस्य नाम कम्बुग्रीवः आसीत्। सः अपि तस्मिन् सरोवरे एव वसति स्म। कम्बुग्रीवः कः आसीत्? कम्बुग्रीवः एकः कूर्मः आसीत्। कूर्मः इत्युक्ते कच्छपः। कूर्मः कुत्र प्रतिवसति स्म? कूर्मः अपि तत्रैव अर्थात् सरोवरे प्रतिवसति स्म। तत्रैव इत्यत्र पदद्वयम् अस्ति। तत्र एव। तत्रैव इत्युक्ते वहीं। कम्बुग्रीवः कयोः मित्रम् आसीत्? कम्बुग्रीवः तयोः हंसयोः मित्रम् आसीत्। अथ एकदा धीवराः तत्र आगच्छन्। अस्मिन् वाक्ये क्रियापदम् अन्विषन्तु। अस्मिन् वाक्ये आगच्छन् इति क्रियापदम् अस्ति। आगच्छन् इति भूतकालरूपम् अस्ति, बहुवचनम् अस्ति। आगच्छन् इत्युक्ते आगतवन्तः। के आगच्छन्? धीवराः आगच्छन्। धीवराः इत्युक्ते मत्स्यमारकाः, फिशर्मैन्। तर्हि धीवराः कुत्र आगच्छन्? धीवराः तत्र आगच्छन्। तत्र इत्युक्ते तं सरोवरं प्रति। ते अकथयन्, वयं श्वः मत्स्यकूर्मादीन् मारयिष्यामः। ते इत्युक्ते ते धीवराः। अकथयन् इत्युक्ते उक्तवन्तः। ते धीवराः अकथयन्, वयं श्वः मत्स्यकूर्मादीन् मारयिष्यामः। श्वः इत्युक्ते अग्रिमदिने, टुमारो। मत्स्यकूर्मादीन् इत्युक्ते मीनाः, कच्छपाः इत्यादीन्। मारयिष्यामः इत्यत्र मृ इति धातोः लृट् लकारे उत्तमपुरुषस्य बहुवचनम् अस्ति। वाक्यार्थम् अवगच्छामः। ते धीवराः तं सरोवरं प्रति आगतवन्तः। तत्र ते उक्तवन्तः, वयं श्वः आगमिष्यामः। अत्र मीनाः सन्ति, कच्छपाः सन्ति। वयं तेषां मारणं करिष्यामः। एवम् एतत् वाक्यं कूर्मः श्रुतवान्। अग्रे किं भवति पश्यामः। एतत् श्रुत्वा कूर्मः अवदत्, मित्रे, किं युवाभ्यां धीवराणां वार्ता श्रुता? अधुना अहं किं करोमि? एतद् श्रुत्वा अर्थात् धीवराणां कथनं श्रुत्वा। धीवराणां वचनं कः श्रुतवान्? धीवराणां वचनं कूर्मः श्रुतवान्। तदनन्तरं कूर्मः किम् अकरोत्? कूर्मः अवदत्। कूर्मः कस्य समीपम् अवदत्? कूर्मः हंसयोः समीपम् अवदत्। कूर्मः किम् अवदत् जानाति वा? कूर्मः अवदत्, मित्रे, किं युवाभ्यां धीवराणां वार्ता श्रुता? मित्र इति शब्दस्य द्विवचनम् अस्ति मित्रे। तस्य सम्बोधनम् अस्ति हे मित्रे। युवाभ्याम् इति पदं त्वया इति शब्दस्य द्विवचनम् अस्ति। वाक्यार्थः अस्ति कूर्मस्य भयम् अभवत्। सः हंसयोः समीपं गच्छति। कूर्मः वदति, भो मित्रे, ये धीवराः अत्र आगतवन्तः, भवन्तो तेषां सम्भाषणं श्रुतवन्तो वा? सः पुनः पृच्छति, अधुना अहं किं करोमि? अर्थात् धीवराः श्वः आगमिष्यन्ति, ते मां मारयिष्यन्ति। सम्प्रति मया किं करणीयम्? मम प्राणरक्षणं कथम्? एवं सः हंसयोः समीपं पृच्छति। हंसो अवदताम्, प्रातः यद् उचितं तत् कर्तव्यम्। कौ अवदताम्? हंसौ अवदताम्। अवदताम् इति पदं भूतकालरूपम् अस्ति, द्विवचनम् अस्ति। अत्र हंसौ इति कर्तृपदं द्विवचने अस्ति। अतः अवदताम् इति क्रियापदम् अपि द्विवचने अस्ति। हंसो किम् अवदताम्? हंसो अवदताम्, प्रातः यद् उचितं तत् कर्तव्यम्। उचितम् इत्युक्ते समीचीनम् अथवा योग्यम्। कर्तव्यम् इत्युक्ते करणीयम्, करना चाहिए। हंसो वदतः, धीवराः तु श्वः आगमिष्यन्ति। श्वः प्रातः काले
कमपि योग्यम् उपायं करिष्यामः। परन्तु कूर्मः किं चिन्तयति? कूर्मः चिन्तयति यत्किमपि करणीयं सम्प्रति एव करणीयम्। अतः कूर्मः अवदत्, मैवं तद् यथाहम् अन्यं ह्रदं गच्छामि तथा कुरुतम्। मैवम् इत्यत्र पदद्वयम् अस्ति, मा एवम्। मैवम् इत्युक्ते मास्तु। यथाहम् इत्यत्र अपि पदद्वयम् अस्ति, यथा अहम्। ह्रदम् अर्थात् सरोवरम्, द पाउण्ड्। कूर्मः चिन्तयति अत्र धीवराः आगमिष्यन्ति, प्रातःकालपर्यन्तं प्रतीक्षा मास्तु। इदानीम् एव उपायः आवश्यकः। एनं सरोवरं त्यक्त्वा अन्य सरोवरं प्रति कथं गन्तव्यं तत् चिन्तनीयम्। यथा अहम् अन्यं सरोवरं प्रति गच्छामि तथा कुरुतम्। अत्र कुरुतम् इति शब्दः क्रियापदम् अस्ति। कृधातोः लोट् लकारस्य मध्यमपुरुषस्य द्विवचनम् अस्ति। हंसो किम् अवदताम्? हंसो अवदताम् आवां किं करवाव? पश्यन्तु, अस्मिन् वाक्ये आवाम् इति कर्तृपदम् अस्ति, द्विवचने अस्ति। अतः करवाव इति क्रियापदम् अपि द्विवचने अस्ति। आवां किं करवाव अर्थात हम दोनों क्या करें? कूर्मः अवदत्, अहं युवाभ्यां सह आकाशमार्गेण अन्यत्र गन्तुम् इच्छामि। कः अवदत्? कूर्मः अवदत्। कूर्मः काभ्याम् अवदत्? कूर्मः हंसाभ्याम् अवदत्। सः हंसाभ्यां सह कुत्र गन्तुम् इच्छति स्म? सः हंसाभ्यां सह अन्यत्र अर्थात् अन्य सरोवरं प्रति गन्तुम् इच्छति स्म। सः केन मार्गेण अन्यत्र गन्तुम् इच्छति स्म? सः आकाशमार्गेण अन्यत्र गन्तुम् इच्छति स्म। किं कूर्मः डयते? न खलु। तर्हि सः कथं गमिष्यति? एवं हंसो अचिन्तयताम्। एवं विचिन्त्य हंसो अवदताम्। अत्र कः उपायः? हंसो प्रश्नम् अकुरुताम्, भवान् कथम् आकाशमार्गेण गमिष्यति? अत्र कः उपायः? उपायः इत्युक्ते युक्तिः, ट्रिक्। तदा कच्छपः वदति, युवाभ्यां काष्ठदण्डम् एकं चञ्च्वा धारयतम्। कच्छपः उपायं वदति, युवाम् एकं काष्ठदण्डं स्वीकुरुतं, तं काष्ठदण्डं चञ्च्वा धारयतम्। काष्ठदण्डः इत्युक्ते यष्टिः, चञ्च्वा इत्युक्ते चञ्चुद्वारा। चञ्च्वा इति पदं चञ्चु इति स्त्रीलिङ्गशब्दस्य तृतीया विभक्तेः एकवचनम् अस्ति। धारयतम् इत्यत्र द्विधातुः अस्ति। लोट् लकारस्य प्रथमपुरुषस्य द्विवचनम् अस्ति। धारयतम् इत्युक्ते ग्रहणं कुरुतम्। अग्रे कच्छपः वदति, अहं काष्ठदण्डमध्ये अवलम्ब्य युवयोः पक्षबलेन सुखेन गमिष्यामि। काष्ठदण्डमध्ये इत्युक्ते काष्ठदण्डस्य मध्ये, अवलम्ब्य इत्युक्ते लम्बनं कृत्वा, हैविंग होल्ड। युवयोः इति पदं युष्मद् इति शब्दस्य षष्ठी विभक्तेः द्विवचनम् अस्ति। पक्षबलेन इत्युक्ते पक्षयोः शक्त्या अर्थात् विद द स्ट्रेंथ ऑफ विंग्स। सुखेन इत्युक्ते आनन्देन, विना कष्टं। गमिष्यामि इत्यत्र गम् धातुः अस्ति। लुडित् लकारस्य उत्तमपुरुषस्य एकवचनम् अस्ति। कूर्मस्य कथनस्य अभिप्रायः अस्ति, युवां चञ्च्वा काष्ठदण्डस्य ग्रहणं कुरुतम्, अहं काष्ठदण्डे अवलम्बनं करोमि। युवाम् आकाशमार्गेण डयतम्, अहं युवयोः पक्षबलेन विना कष्टं गमिष्यामि। कूर्मः कुत्र अवलम्बनं करोति? कूर्मः काष्ठदण्डे अवलम्बनं करोति। कूर्मः केन मार्गेण गन्तुम् इच्छति? कूर्मः आकाशमार्गेण गन्तुम् इच्छति। कूर्मः कयोः पक्षबलेन गमिष्यति? कूर्मः हंसयोः पक्षबलेन गमिष्यति। कूर्मस्य एनम् उपायं श्रुत्वा हंसो किम् अकथयताम्? हंसो अकथयताम्, सम्भवति एषः उपायः,
किन्तु अत्र एकः अपायः अपि वर्तते। कौ अकथयताम्, हंसौ अकथयताम्। अकथयताम् इत्यत्र कथ धातुः अस्ति। लङ्लकारस्य प्रथमपुरुषस्य द्विवचनम् अस्ति। हंसो किम् अकथयताम्, हंसो अकथयताम् सम्भवति एषः उपायः, किन्तु अत्र एकः अपायः अपि वर्तते। अपायः इत्युक्ते दुष्परिणामः, हानिः। हंसयोः कथनस्य अभिप्रायः अस्ति कूर्मस्य उपायः उत्तमः अस्ति, परन्तु तस्य कारणात् कष्टम् अपि भवितुम् अर्हति। कीदृशं कष्टम् इति अग्रे पश्यामः। हंसौ वदतः आवाभ्यां नीयमानं त्वाम् अवलोक्य जनाः किञ्चित् वदिष्यन्ति एव। यदि त्वमुत्तरं दास्यसि तदा तव मरणं निश्चितम्। वाक्यार्थः अस्ति आवां भवन्तं न यावः, एवं जनाः भवन्तं पश्यन्ति। यदा पश्यन्ति तदा किमपि वदिष्यन्ति। यदि भवान् उत्तरं दास्यति तर्हि तव मृत्युः निश्चयेन भविष्यति। आवाभ्याम् इति अस्मत् शब्दस्य तृतीया विभक्तेः द्विवचनम् अस्ति। नियमानम् इत्युक्ते ले जाते हुए, बीइंग कैरीड। त्वाम् अवलोक्य इत्यत्र पदद्वयम् अस्ति। त्वाम् अवलोक्य, त्वाम् अवलोक्य इत्युक्ते तुमको देखकर। त्वमुत्तरम् इत्यत्र पदद्वयम् अस्ति। त्वम् उत्तरम्। दास्यसि इत्युक्ते दोगे। वदिष्यन्ति इत्युक्ते बोलेंगे। कूर्मः काभ्यां नीयमानः अस्ति? कूर्मः हंसाभ्यां नीयमानः अस्ति। नीयमानः इत्युक्ते बीइंग कैरीड। कूर्मम् अवलोक्य के वदिष्यन्ति? कूर्मम् अवलोक्य जनाः वदिष्यन्ति। यदि कूर्मः उत्तरं दास्यति तदा किं भविष्यति? यदि कूर्मः उत्तरं दास्यति तदा तस्य मरणं भविष्यति। कथं मरणं भविष्यति? यदा जनाः किमपि वदिष्यन्ति तदा कूर्मः अपि मुखम् उद्घाटयिष्यति, किमपि प्रत्युत्तरं वदिष्यति। सः भूमौ पतिष्यति, तदा निश्चयेन तस्य मरणं भविष्यति। अग्रे हंसो अवदताम्, अतः त्वम् अत्रैव वस। अर्थात् हंसो जानीतः यत् कूर्मः वाचालः अस्ति, अतः हंसद्वयं वदति आकाशे गमनं मास्तु, साहसं मास्तु। भवान् अत्रैव अर्थात् अस्मिन् सरोवरे एव वसतु। अत्रैव इत्यत्र पदद्वयम् अस्ति। अत्र एव। वस इत्यत्र वस् धातुः अस्ति। लोट् लकारस्य मध्यमपुरुषस्य एकवचनम् अस्ति। एवं हंसयोः उपदेशं श्रुत्वा कूर्मः किं करोति? तत् श्रुत्वा क्रुद्धः कूर्मः अवदत्, किमहं मूर्खः? अत्र क्रुद्धः इति पदं कूर्मस्य विशेषणम् अस्ति। क्रुद्धः इत्युक्ते कुपितः। हंसयोः वाक्यं श्रुत्वा कूर्मस्य क्रोधः आयाति। कुपितः कूर्मः वदति, किम् अहं न जानामि? यदि मुखम् उद्घाटयिष्यामि चेत् नीचैः पतिष्यामि। अहं सर्वं जानामि। उत्तरं न दास्यामि, किञ्चिदपि न वदिष्यामि। अतः अहं यथा वदामि तथा युवां कुरुतम्। कूर्मस्य कथनस्य अभिप्रायः अस्ति, यदा जनाः वदिष्यन्ति तदा अहं प्रत्युत्तरं न दास्यामि, मुखं न उद्घाटयिष्यामि। अतः अत्र अपायः न वर्तते। अतः अहं यम् उपायम् उक्तवान् तदनुसारं युवां कुरुतम्। इदानीं हंसौ कूर्मस्य उपायम् अङ्गीकृतवन्तौ। हंसौ चञ्चुमध्ये काष्ठदण्डं धृतवन्तौ। कूर्मः मुखेन दण्डं गृहीतवान्। काष्ठदण्डे कूर्मः लम्बमानः अस्ति। एवं काष्ठदण्डे लम्बमानं कूर्मं गोपालकाः अपश्यन्। के अपश्यन्? गोपालकाः अपश्यन्। गोपालकाः इत्युक्ते गोचारकाः अथवा कौहर्ड्स्। अपश्यन् इत्युक्ते दृष्टवन्तः। गोपालकाः कम् अपश्यन्? गोपालकाः कूर्मम् अपश्यन्। गोपालकाः कीदृशं कूर्मम् अपश्यन्?
गोपालकाः काष्ठदण्डे लम्बमानं कूर्मम् अपश्यन्। काष्ठदण्डे इत्युक्ते लकड़ी के डंडे पर, लम्बमानं कूर्मम् इत्युक्ते लटकते हुए कछुए को। अत्र लम्बमानम् इति कूर्मस्य विशेषणपदम् अस्ति। अग्रे पठामः। पश्चात् अधावन् अवदन् च हम हो महदाश्चर्यं हंसाभ्यां सह कूर्मोऽपि उड्डीयते। के अधावन् गोपालकाः अधावन्। अधावन् इत्यत्र धाव धातुः अस्ति। लङ्लकारस्य प्रथमपुरुषस्य बहुवचनम् अस्ति। गोपालकाः किम् अवदन्? गोपालकाः अवदन् हम हो महत् आश्चर्यं हंसाभ्यां सह कूर्मः अपि उड्डीयते। हं हो इति आश्चर्यसूचक उद्गारः अस्ति। महदाश्चर्यम् इत्यत्र पदद्वयम् अस्ति। महद् आश्चर्यम्। महदाश्चर्यम् इत्युक्ते वेरी सरप्राइजिंग। उड्डीयते इत्युक्ते उड्डयनं करोति अथवा इज फ्लाइंग। किमर्थं गोपालकानाम् आश्चर्यं जातं? कूर्मः तु भूमौ विचरति, तस्य पक्षौ न स्तः, सः कथम् आकाशे गच्छति? एवं गोपालकानाम् आश्चर्यं जातम्। कश्चित् वदति यद्ययं कूर्मः कथमपि निपतति तदा अत्रैव पक्त्वा खादिष्यामि। यद्ययम् इत्यत्र पदद्वयम् अस्ति। यदि अयम्। अयम् इत्युक्ते एषः। कथमपि इत्यत्र अपि पदद्वयम् अस्ति। कथम् अपि। पक्त्वा इत्युक्ते पक्वं कृत्वा। एकः अन्यः गोपालकः वदति कूर्मस्य पाकं करिष्यामि, अत्रैव अर्थात् अस्मिन् स्थाने एव खादिष्यामि इति स्वस्य इच्छां प्रकटीकरोति। अग्रे अपरः अवदत् सरस्तीरे दग्ध्वा खादिष्यामि, अर्थात् एकः अन्यः गोपालकः अस्ति। सः वदति अहं कूर्मं सरोवरस्य तटे नयामि, तत्र अग्नौ दग्ध्वा अर्थात् दहनं कृत्वा खादिष्यामि। अपरः कथं खादिष्यति? अपरः दग्ध्वा खादिष्यति। अपरः इत्युक्ते अन्यः। दग्ध्वा अर्थात् दहनं कृत्वा। कुत्र दग्ध्वा खादिष्यति? सरस्तीरे दग्ध्वा खादिष्यति। सरस्तीरे इत्यत्र पदद्वयम् अस्ति। सरः तीरे च, अर्थात् सरोवरस्य तटे। तदा अन्यः किम् अकथयत्? अन्यः अकथयत् गृहं नीत्वा भक्षयिष्यामि इति। अन्यः कश्चन गोपालकः अस्ति। सः वदति अहं कूर्मं गृहं नयामि, गृहे एतं खादिष्यामि इति। अन्यः किम् अकथयत्? अन्यः अकथयत् गृहं नीत्वा भक्षयिष्यामि। कुत्र भक्षयिष्यामि? गृहं नीत्वा भक्षयिष्यामि। गृहं नीत्वा इत्युक्ते हैविंग टेकन होम। तेषां तद्वचनं श्रुत्वा कूर्मः क्रुद्धः जातः। मित्राभ्यां दत्तं वचनं विस्मृत्य सः अवदत् यूयं भस्म खादत। केषां वचनं श्रुत्वा कूर्मः क्रुद्धः जातः? तेषां गोपालकानां वचनं श्रुत्वा कूर्मः क्रुद्धः जातः। किमर्थं सः क्रुद्धः जातः? एकः वदति पक्त्वा खादिष्यामि, अपरः वदति दग्ध्वा खादिष्यामि, अन्यः वदति गृहं नीत्वा भक्षयिष्यामि। स्वस्य मारणविषये एतादृशानि वचनानि श्रुत्वा सः क्रुद्धः जातः। तदा कूर्मः किं विस्मृतवान्? कूर्मः मित्राभ्यां दत्तं वचनं विस्मृतवान्। दत्तं वचनम् इत्युक्ते दिए हुए वचन को। दत्तम् इति विशेषणम् अस्ति, वचनम् इति विशेष्यम् अस्ति। कूर्मः मित्रयोः वचनं विस्मृत्य किम् अवदत्? सः अवदत् यूयं भस्म खादत। विस्मृत्य अर्थात् विस्मरणं कृत्वा अथवा हैविंग फॉरगॉटन। भस्म इत्युक्ते राख अथवा एशेस। यूयम् इति कर्तृपदं बहुवचने अस्ति, अतः खादत इति क्रियापदम् अपि बहुवचने अस्ति। अर्थात् कूर्मः गोपालकानां वचनानि शृणोति। सः कोपेन वदति यूयं भस्म खादत। एतद् एकं निन्दावचनम् अस्ति।
एतस्य अर्थः अस्ति यूयं मरणं प्राप्नुत इति। यदा कूर्मः एतद्वाक्यम् अवदत् तदा किम् अभवत्? तत्क्षणमेव कूर्मः दण्डात् भूमौ पतितः। तत्क्षणमेव इत्यत्र सन्धिः अस्ति तत् क्षणम् एव, अर्थात् तस्मिन् समये एव। पश्यन्तु, कूर्मः दण्डे अवलम्बमानः आसीत्। यदा सः निन्दावचनं वदति तस्मिन् समये एव दण्डात् भूमौ पतति। कः भूमौ पतितः? कूर्मः भूमौ पतितः। भूमि इति स्त्रीलिङ्गशब्दस्य सप्तमी विभक्तेः एकवचनम् अस्ति भूमौ इति। पतितः इत्युक्ते भ्रष्टः अथवा फलन्। कूर्मः कस्मात् भूमौ पतितः? कूर्मः दण्डात् भूमौ पतितः। पश्यन्तु अग्रे किं भवति। गोपालकाः कूर्मं गृह्णन्ति। गोपालकैः सः मारितः। कूर्मः कैः मारितः? कूर्मः गोपालकैः मारितः। गोपालकैः इत्युक्ते बै द कौहर्ड्स्। गोपालक इति पुंलिङ्गशब्दस्य तृतीया विभक्तेः बहुवचनम् अस्ति गोपालकैः इति। मारितः इत्युक्ते किल्ड्। जनानां वचनं श्रुत्वा कूर्मः क्रुद्धः भवति। कूर्मः मुखम् उद्घाटयति, निन्दावचनं वदति, तदा भूमौ पतति। एवं पतितं कूर्मं गोपालकाः मारयन्ति। अत एवोक्तं सुहृदां हितकामानां वाक्यं यो नाभिनन्दति स कूर्म इव दुर्बुद्धिः काष्ठाद् भ्रष्टो विनश्यति। सुभाषितस्य पदविभागं पश्यन्तु। सुहृदां हितकामानां वाक्यं यः न अभिनन्दति सः कूर्मः इव दुर्बुद्धिः काष्ठाद् भ्रष्टः विनश्यति। सुभाषितस्य अन्वयं पश्यामः। यः मनुष्यः सुहृदां हितकामानां वाक्यं न अभिनन्दति सः मनुष्यः दुर्बुद्धिः काष्ठाद् भ्रष्टः कूर्मः इव विनश्यति। कः विनश्यति? दुर्बुद्धिः विनश्यति। कीदृशः दुर्बुद्धिः विनश्यति? यः सुहृदां हितकामानां वाक्यं नाभिनन्दति सः दुर्बुद्धिः विनश्यति। सुहृदाम् इत्यस्य विशेषणपदम् अस्ति हितकामानां। सुहृदाम् इत्यत्र सुहृत् शब्दस्य षष्ठी विभक्तिः अस्ति। अतः हितकामानाम् इत्यत्र अपि षष्ठी विभक्तिः अस्ति। सुहृदां हितकामानाम् इत्युक्ते हितैषिणां मित्राणां। वाक्यम् इति नपुंसकलिङ्गशब्दः अस्ति। द्वितीया विभक्तेः एकवचनम् अस्ति। नाभिनन्दति न अभिनन्दति इति पदद्वयम् अस्ति। नाभिनन्दति इत्युक्ते न स्वीकरोति अथवा न प्रशंसति। काष्ठाद् इति नपुंसकलिङ्गशब्दः अस्ति। पंचमी विभक्तेः एकवचनम् अस्ति। वाक्यार्थः अस्ति यः जनः हितैषिमित्राणां वचनं न पालयति सः विनश्यति। हंसौ कूर्मस्य हितैषिमित्रे आस्ताम्। तौ कूर्मस्य कृते उपदेशं कृतवन्तौ, किन्तु सः मित्रयोः वचनं न श्रुतवान्। एवं सः विनाशं प्राप्तवान्। अतः अस्माभिः किं करणीयं? मित्राणि अस्माकं हितम् इच्छन्ति, अतः मित्रवचनस्य पालनं करणीयम्। तात्पर्यम् अस्ति कूर्मः एवं स्वस्य अविवेककारणतः नाशं प्राप्तवान्। अतः एव उक्तं यः जनः हितैषिमित्राणां वचनं न स्वीकरोति सः अविवेकी भवति। यथा अविवेकी कच्छपः मित्रवचनं निर्लक्ष्य दण्डात् पतितः सन् मृतः अभवत्, तथैव अविवेकी जनः अपि नाशं प्राप्नोति। अधुना श्लोकस्य हिन्द्यर्थं पश्यामः। इसलिए कहा गया है जो अविवेकी व्यक्ति अपने हित चाहने वाले मित्रों की बात को नहीं मानता है वह मूर्ख डंडे से गिरे हुए कछुए की तरह मिट जाता है। अधुना आंग्लार्थं पश्यामः। Therefore it is said, an idiot who doesn't follow the advice
of his well-wishing friends perishes like foolish tortoise that fell down from the stick. अस्मिन् पाठे आगतानि कानिचन क्रियापदानि एवं सन्ति। लङ्लकारस्य प्रथमपुरुषस्य एकवचने अवदत्, द्विवचने अवदताम्, अकथयताम्, बहुवचने आगच्छन्, अपश्यन्, अधावन्, अकथयन्, अवदन्। लोट्लकारस्य मध्यमपुरुषस्य एकवचने वस, द्विवचने कुरुतम्, धारयतम्, कुरुतम्। उत्तमपुरुषस्य द्विवचने करवाव। लृट्लकारस्य प्रथमपुरुषे बहुवचने वदिष्यन्ति, मध्यमपुरुषस्य एकवचने दास्यसि। उत्तमपुरुषे एकवचने खादिष्यामि, भक्षयिष्यामि, गमिष्यामि, दास्यामि, वदिष्यामि। उत्तमपुरुषे बहुवचने मारयिष्यामः इत्येवं क्रियापदानि सन्ति। अस्मिन् पाठे आगतानि विशेषणविशेष्यपदानि एतानि सन्ति। एकः कूर्मः, यत् उचितं तत्, अन्यं ह्रदं। कः उपायः? काष्ठदण्डम् एकम्। एषः उपायः, एकः अपायः। नीयमानं त्वां, मरणं निश्चितं। क्रुद्धः कूर्मः, अहं मूर्खः। लम्बमानं कूर्मं, महत् आश्चर्यं। तत् वचनं, दत्तं वचनं। कूर्मः पतितः, सः मारितः। सुहृदां हितकामानाम्। एतावता द्वितीयपाठस्य वाचनसहितं विवरणं समाप्तम्। अभ्यासभागे पुनः मिलामः। धन्यवादः।